हाँ, वाहनं कुत्र अस्ति? अत्र किं, का, अपि च कः ओ, प्रश्नत्रयमस्ति किल? वाहनं कः कम् अस्ति न, किम् वाहन अस्ति? नपुंसकलिङ्गपदमस्ति, कः इति पुल्लिङ्गे अस्ति। वाहनं किम् हाँ, अस्ति? वाहनं किं वाहनम् इति प्रष्टुं शक्यते, परन्तु कः इति उपयुज्य एकं वदतु, वा कः इति। कः? हाँ, रामः कः गच्छति? हा, तत्र कुत्र गच्छति इति भवति प्रश्नः। पर ओके, भगत् अहं वदामि पुनः उदाहरणं। रामस्य सहोदरः कः भगत् इति ओके प्रश्नः, एवं कः इति भवति। पुनः चिन्तयतु, अग्रे वदति। अग्रे वदतु। विद्या श्रीधरन् महोदय वदति वा? आम्, विद्युद्दीपः गृहे कः अस्ति? तत्र किं कुत्र अस्ति इति भवति। ओ, हा, आम्, अस्य अत्र उदाहरणं पश्यन्तु। रामस्य सहोदरः कः, रामस्य पत्नी का, एवं उदाहरणानि सन्ति। मित्रस्य सहोदरः कः? हा, भवितुमर्हति। हा, युवती का अस्ति? उत्तमं। आम्, आम्, अत्र फलं नपुंसकलिङ्गपदं, किं हा, किं फलं तत् किं फलं? हा, तत्फलं किम्, अथवा हा, तत् किं फलं फलं, किं? किं फलम्। अस्तु, स्वतन्त्र महोदय, गोविन्द महोदय आगत। आम्, नमो नमः महोदय। रामः का गच्छति? न, नो नो, तत्र रामः का वसति? नो, कुत्र वसति इति भवति। कुत्र? ओ ओके हा, ओके। आङ्ग्लभाषायां वयं हू इति अस्ति किल, अथवा तत्र सन्दर्भेण वक्तुं शक्यते। आम्, रामस्य, रामस्य पत्नी का? हा, तथैव हाँ, भरतस्य पत्नी का इति वक्तुं शक्यते। हा, तत्र सीता। स्त्रीलिङ्गपदम् अयोध्यायाः समीपे नदी का, एवं। सुरुयार। हा, सरयू नदी। हा, अ, सीतायाः अम, अ, नो, जनक का कः का? उत्तमं। हा, जनकः कः। हा, अ, अ, पुस्तकं किं किं हा, पुस्तकं? उत्तमम्, उत्तमम्। अत्र विद्या शिवकुमार महोदय, भवती उक्तवती वा पूर्वं? न। न, अस्तु। हा, एतस्याः नाम कः? किं नाम इति नपुंसकलिङ्गपदम्। ओ, नाम हा, नपुंस नपुंसकलिङ्गम्। आम्, ओहो, ओके। अस्तु, एतस्याः नाम किं, एतस्याः नपुंसकलिङ्गे नाम अस्ति। हा, एतस्याः नाम किं? हा, गजः कः अस्ति? हा, अस्तु, लेखनी का अस्ति? उत्तमम्, उत्तमं। कृष्णमहोदय। महोदय, आम्, बालक नाम का? बालिका नाम, नाम कः? बालकस्य नाम किम्? किम्? नाम इति नपुंसकलिङ्गे अस्ति, अतः किम् ओके। इति नपुंसकलिङ्गे वक्तव्यम्। धन्यवाद धन्यवाद। कृष्णमहोदय, भवान् उक्तवान् वा? आम्, आ, आ, बालकः बालकः नाम, बालकस्य नाम किम्? हा,
शुनकः शुनकः कः उत्तमम्। महिला का उत्तमम्। आम्, तथैव भवन्तः सर्वे लिखितवन्तः किल, दशनामानि पुल्लिङ्गे, नपुंसकलिङ्गे, स्त्रीलिङ्गे, तानि एव उपयुज्य किं, कः, का इति वक्तुं शक्यते। अस्तु, कुत्र इति गोविन्दमहोदय, भवान् वक्तुम् इच्छति वा किमपि? भवान् अनुवर्तयतु। तत्र पूर्वतन पाठः इत्युक्ते यत् वयं गतसप्ताहे पठितवन्तः, भवान् अनुवर्तनं कुर्वन् अस्ति, पुनरावर्तनं तद् समापयतु भवान्। अस्तु अस्तु अस्तु, अग्रे कुत्र इति प्रश्नः, ककारेषु कुत्र इति प्रश्नः। सर्वे एकैकं वाक्यं वदन्तु कुत्र इति उपयुज्य। कृष्णमहोदय, भवान् वदति वा? आम् रामः कुत्र गच्छति? उत्तमम्। चित्रा महोदय, भवती वदति वा? शिक्षकः कुत्र गच्छति? उत्तमं। सुन्दर महोदय? जनकः कुत्र गच्छति? अस्तु, गच्छति इति विहाय अन्यत् पदं वदन्तु। शिवकुमार महोदय? नवनीतः महोदय कुत्र वसति? उत्तमं। स्वतन्त्रा महोदय? नागराज महोदय कुत्र अस्ति? अस्तु, उत्तमं। विद्याश्रीधरन् महोदय? विद्युद्दीपः गृहे कुत्र अस्ति? उत्तमं। गौरी महोदय? सैनिकः कुत्र आगच्छति? उत्तमम्। अग्रे कति इति प्रश्नः। कति फलानि सन्ति इति एकम् उदाहरणं। सर्वदा बहुवचने अस्ति क्रियापदं कति इति। अस्तु, प्रथमं कः वा का वदति? नवनीत महोदय, एक प्रश्न अस्ति। हाँ। Can I say ask in English quickly? आमां, So kutra was pumlingam, right? So what is the equivalent strilingam and napumsakalingam for that? कुत्र इत्यस्य लिङ्गं नास्ति, अव्ययमस्ति। So for kim there was lingam veda Aam. asti, but for Yes. kutra Aam. lingam vedam nasti. So then we Aam. could have said balika kutra asti and all that, right? Vastram kutra asti. Same. आम् आमां। किम् धन्यवाद. इत्यस्य एव लिङ्गम् अस्ति। सप्तककारेषु किम् इत्येव नपुंसकलिङ्गे अस्ति। अन्ये सर्वे अपि ते अव्ययानि, अन्यानि सर्वाणि अव्ययानि सन्ति। Okay. अस्तु, प्रश्नः वा? न वदतु। कति भवत्याः गृहे कति जनाः सन्ति? कति जनाः सन्ति? उत्तमम्। अग्रे कः वदति वा का वा? वदतु महोदय। कति चूरिकाः सन्ति? उत्तमम्। अग्रे वदतु। समीपे कति वाहनानि सन्ति? उत्तमम्। स्वतन्त्रा महोदय? कति बालकः ग्रन्थम् अस्ति? लाइब्रेरी, गोइंग टू लाइब्रेरी, हाउ मेनी किड्स? कति पुनः वदतु। बालकः पाठशाला अस्ति? कति बालकः, हाउ मेनी किड्स आर कमिंग टू स्कूल? किञ्चित् कॉम्प्लिकेटेड अस्ति। ओके, कति बालकः? सरलं वाक्यं करोतु। कति बालकः अस्ति? सन्ति। सन्ति, प्लूरल्। ओके, सन्ति सन्ति। कति इति यदा भवति तदा सर्वदा बहुवचने, क्रियापदं सर्वदा बहुवचने अस्ति।
अस्तु गौरी महोदय कति पुष्पाणि सन्ति? उत्तमं विद्याशिवकुमार महोदय मम वर्गः कति छात्राः सन्ति? मम वर्गे मम वर्गे हाँ सप्तमी भक्ति वर्गे कति छात्राः सन्ति? कति छात्राः सन्ति? आम् सर्वे उक्तवन्तः वा? चित्रा महोदय आम् भवत्याः कति वत्साः सन्ति? उत्तमं How many children do you have? आमां वत्साः. कति वत्साः सन्ति? अस्तु अग्रे कदा इति प्रश्नः कदा इति प्रश्नः सुन्दर महोदय वदति वा? अस्तु अहम् एकम् उदाहरणं वदामि प्रथमं भवान् कदा उत्तिष्ठति इति प्रश्नः अस्तु वदतु महोदय जनकः कदा आगच्छति? उत्तमं विद्याशिवकुमार महोदय छात्राः कदा विद्यालयं गच्छति? छात्राः गच्छन्ति उत्तमं कृष्ण महोदय बालकः कदा बालकः कदा भोजनं खादति? कदा भोजनं खादति? उत्तमं बालकः एकवचने वा? बालकः हाँ उत्तमं स्वतन्त्रा महोदय भवान् कदा पठति? उत्तमं विद्याश्रीधरन् महोदय छात्राः कदा क्रीडाङ्गणं गच्छन्ति? उत्तमं चित्रा महोदय भवती कदा कार्यालयं गच्छति? उत्तमं गौरी महोदय भवती कदा योगासनं करोति? उत्तमम् अधुना कुतः इति प्रश्नः वयं कुतः इति पुनरावर्तनं कृतवन्तः वा? न अभवत् अस्तु तावदेव महोदय अस्तु सम्यक् उत्तमं सम्यक् तत्र नमस्ते महोदय. नमस्ते नमस्ते नमस्ते। तर्हि तत्र गतसप्ताहे वयं प्रथमवर्गः आसीत् गतवर्गः कदा आसीत् नववादे ज़ूम् इत्युक्ते एकक्षणम् ज़ूम् इत्युक्ते किञ्चित् भिन्नं तत्र ज़ूम् नाम साधनं भवति साधनम् इत्युक्ते प्रश्नः भिन्नः कथम् आसीत् कथं वर्गः अभवत् ज़ूम् माध्यमेन अभवत् इति वदामः सः भिन्नः प्रश्नः कदा आसीत् गत मङ्गलवासरे आसीत् सो मङ्गलवासरः तत्र दिनाङ्कः कः गत मङ्गलवासरे दिनाङ्कः कः आसीत् अद्य तु फेब्रुवरी 6 अस्ति गतसप्ताहे कः दिनाङ्कः आसीत् 31 जनवरी 30 31 न 30 जनवरी 30 किल तत्र अस्तु सो जनवरी 30 अभवत् अद्य कः दिनाङ्कः मङ्गलवासरः फेब्रुवरी 6 अस्ति 6 दिनाङ्कः 6 दिनाङ्कः तत्र एतस्मिन् विषये अपि वयम् अनन्तरं पठामः 6 इत्युक्ते किमर्थं 6 अनन्तरं पठामः इदानीं तु तत्र जनवरी 30 वर्गः आसीत् अद्य फेब्रुवरी 6 अस्ति सो तन्मध्ये जनवरी 31 आसीत् फेब्रुवरी 1 आसीत् फेब्रुवरी 2 दिनाङ्कः आसीत् फेब्रुवरी 3 दिनाङ्कः आसीत् फेब्रुवरी 4 दिनाङ्कः आसीत् फेब्रुवरी
पञ्चमः दिनाङ्कः, अद्य तु 6 दिनाङ्कः। सो तत्र जनवरी 30 वर्गः आसीत्, वर्गः समाप्तः। अनन्तरं जनवरी 31 तद्दिने भवन्तः संस्कृतम् उक्तवन्तः वा गृहे? लास्ट वेन्स्डे आफ्टर द डे आफ्टर द क्लास भवन्तः संस्कृतस्य अभ्यासं कृतवन्तः वा गृहे? किञ्चित् वा? किञ्चित् ये कृतवन्तः एवं कुर्वन्तु। कण्ठस्थी कृतवन्तः। कण्ठस्थी किमपि भवतु, किञ्चित् अभ्यासं तत्र तत्र वाक्यं वदामः अथवा श्लोकं वदामः, यत्किमपि भवतु, वयं तत्र किञ्चित् संस्कृतस्य अभ्यासं कृतवन्तः, किञ्चित् वा कृतवन्तः, तथा एवं कुर्वन्तु। कति जनाः? दिस् इस् वी टाकिङ्ग् अबौट् वेन्स्डे जनवरी 31, ओके। थर्स्डे फेब्रुवरी 1 के तथा अभ्यासं कृतवन्तः? किञ्चित् किञ्चित् एव भवतु, चिन्ता नास्ति। कृष्णमहोदयः, स्वतन्त्र, चित्र, विद्या, शिवकुमार, अस्तु। अनन्तरं शुक्रवासरः फेब्रुवरी 1 नो फेब्रुवरी 2 वा शुक्रवासरः? फेब्रुवरी 2 शुक्रवासरे के कृतवन्तः अभ्यासं? लघु किञ्चित्। अस्तु। किञ्चित्। शनिवासरे फेब्रुवरी 3 अभ्यासं कृतवन्तः? अस्तु। भानुवासरे फेब्रुवरी 4 अभ्यासं कृतवन्तः? अस्तु। सोमवासरः यः फेब्रुवरी 5 अभ्यासं कृतवन्तः द्वित्राः? अद्य वर्गः तु इदानीम् अस्ति, अद्य कृतवन्तः? अत्र किमर्थम् एवं प्रश्नं पृष्टवान् इत्युक्ते, अभ्यासः इत्युक्ते प्रतिदिनम् अभ्यासः करणीयः इति। तत्र वन्स् इन् अ ब्लू मून् इति वदामः किल, तथा नास्ति, प्रतिदिनं करणीयम्। अस्तु, वर्गम् आगच्छामि, वर्गे पठामि, सः भिन्नः विषयः। तत्र अभ्यासः इत्युक्ते प्रतिदिनं करणीयम्। अस्तु, नवनीतः अथवा गोविन्दः वर्गे अभ्यासं कारयन्ति एव, अस्तु वर्गम् एव गत्वा तत्रैव अभ्यासं करोमि इति भवन्तः चिन्तयन्ति, तद् सप्ताहे एकवारं भवति। तथा भवति तर्हि वर्गः तु प्रति सप्ताहम् एकवारं भवति। अनन्तरम् एषः वर्गः जुलै मासपर्यन्तं भवति, प्रायः 20 अथवा 22 वारं वयं मिलामः। तथा भवति। अभ्यासः केवलम् आन् दोस् डेस् एव भवति, तेषु दिनेषु एव अभ्यासः भवति, अन्येषु दिनेषु अभ्यासः न भवति। तथा भवन्तः कुर्वन्ति तर्हि परीक्षायां कष्टम् अनुभवन्ति। तदर्थमेव प्रतिदिनम् अभ्यासं कुर्वन्तु, अस्तु वा? अस्तु, इदानीं नवनीतः तु तत्र प्रश्नार्थक शब्दाः, प्रथमं तु किम् इति प्रश्नः, अनन्तरं कुत्र, अनन्तरं कति, अनन्तरं कदा, एवं चतुर्णामपि अभ्यासं कारितवान्। तत्र इतोपि वयम् एकं योजयामः, प्रश्नं वदामः, उत्तरमपि वदामः। उदाहरणं सीतायाः जनकः कः इति प्रश्नः। उत्तमं, परन्तु उत्तरमपि वदामः। सीतायाः जनकः जनकमहाराजः। अयोध्या अस्ति, अयोध्यायाः राजा दशरथः। अयोध्यायाः राजा कः इति प्रश्नः, कः इति। उत्तरं भवति अयोध्यायाः राजा दशरथः, तथा। न केवलं प्रश्नः, उत्तरमपि वदामः। अवगतम्? यदा अभ्यासं कुर्वन्ति तत्र प्रश्नः अपि भवतु, उत्तरमपि भवतु। अनन्तरम् अन्य प्रश्नः आगतः, तत्र प्रश्नार्थकशब्दाः सन्ति,
अत्र किं लिङ्गं किं यथा नवनीतः उक्तवान् किम् इति प्रश्नार्थकशब्दः यः वर्तते किं कः का तेषु लिङ्गेषु अपि भवति तत् किम् एतत् किं सः कः एषः कः सा का एषा का इति तत्र भवति तथैव कति इति प्रश्नः सः अपि त्रिषु लिङ्गेषु भवति परन्तु रूपं समानं यथा वयम् उक्तवन्तः किल 5 6 7 8 संख्याः सन्ति तत्रापि लिङ्गभेदः वर्तते परन्तु त्रिषु लिङ्गेषु अपि रूपं समानं भवति यदा वयं 5 बालकाः सन्ति इति वदामः तत्र बालकाः इति पुल्लिङ्गे अस्ति तदर्थमेव 5 इति यत् पदमस्ति तत् पदमपि पुल्लिङ्गे एव अस्ति 5 बालिकाः सन्ति इति वदामः बालिकाः इति स्त्रीलिङ्गे अस्ति तत्र 5 यदस्ति तदपि स्त्रीलिङ्गे भवति तत्र रूपं तु समानं तथैव 5 वाहनानि इति वदामः तत्र वाहनानि इति नपुंसकलिङ्गे अस्ति 5 इति यद् पदमस्ति तत् पदं नपुंसकलिङ्गे अस्ति इत्युक्ते पुल्लिङ्गे भवतु स्त्रीलिङ्गे भवतु नपुंसकलिङ्गे भवतु 5 इति रूपं समानं बालकः अथवा बालिका अथवा वाहनम् अथवा बालकाः बालिकाः वाहनानि तत्र तु रूपाणि भिन्नानि भवन्ति किमर्थं भिन्नं पदम् इत्यादिकं अथवा केवलं 5तः आरभ्य संख्या दृष्ट्या त्रिषु लिङ्गेषु भवन्ति लिङ्गं भवति परन्तु रूपं तु समानम् इति तथैव तत्र प्रश्नार्थकशब्दः अस्ति किल कति इति तदपि तथैव त्रिषु लिङ्गेषु अपि भवति उदाहरणं वयं पृच्छामः कति बालकाः सन्ति इति तत्र बालकाः इति पुल्लिङ्गे अस्ति कति इति पुल्लिङ्गे भवति तथैव कति बालिकाः सन्ति इति पृच्छामः बालिकाः इति स्त्रीलिङ्गे अस्ति कति इति स्त्रीलिङ्गे भवति कति वाहनानि सन्ति इति पृच्छामः वाहनानि इति नपुंसकलिङ्गे अस्ति कति इत्यपि नपुंसकलिङ्गे भवति तत्र तु इकारान्तः तत्र पुल्लिङ्गः कति शब्दः अथवा इकारान्तः स्त्रीलिङ्गः तथा परन्तु रूपाणि तु केवलं बहुवचने एव भवन्ति तस्य एकवचने द्विवचने कति शब्दस्य रूपाणि न सन्ति केवलं बहुवचने एव रूपाणि अस्तु यथा 5 6 तेषामपि केवलं बहुवचने एव रूपाणि भवन्ति एकवचने द्विवचने रूपाणि न भवन्ति अवगतवन्तः अस्तु अग्रे सरामः 7 ककाराः वयं 4 ककारान् पठितवन्तः अभ्यासं तेषाम् अभ्यासं कृतवन्तः पञ्चमः ककारः किं कुत्र कति कदा कुतः इति प्रश्नः कुतः श्रीरामः अयोध्यातः आगच्छति श्रीरामः कुतः आगच्छति श्रीरामः अयोध्यातः आगच्छति श्रीकृष्णः गोकुलम् इति स्थानं गोकुलतः आगच्छति श्रीकृष्णः कुतः आगच्छति श्रीकृष्णः गोकुलतः आगच्छति शारदा शृङ्गगिरिः शारदा कुतः आगच्छति शारदा शृङ्गगिरितः आगच्छति शृङ्गगिरि शृङ्गेरी इति वदामः तत्र शारदा मातुः तत्र मन्दिरमस्ति शारदादेवी हाँ शारदा शारदा पुनः काश्मीरतः शारदा आगच्छति कुतः आगच्छति काश्मीरतः आगच्छति कुतः इति प्रश्नः तत्र किं करणीयं किमपि स्थानम् अस्ति कु इति अस्ति किल तत्र स्थानं योजयामः कु इत्यत्र कुतः इति अस्ति कुतः तत्र कु अस्ति किल तत्र स्थानं योजयामः शृङ्गेरीतः अथवा शृङ्गगिरितः अयोध्या अयोध्यातः मथुरा मथुरातः काशी काशीतः तावदेव बहु सुलभम् अस्तु वा इदानीं एकः एकं प्रश्नं पृच्छति द्वितीयः उत्तरं वदति यथा नवनीता
क्षम्यतां भवान् प्रायः अत्र जन्म प्राप्तवान् स्यात्। भवतः भारते भारते वा? हा अस्तु आम्। सम्यक् सम्यक् सम्यक्। हा भवान् भारते भवान् कुतः आगच्छति? अहं कर्णाटकराज्यतः आगच्छामि। आगच्छामि। कुतः आगच्छति इति प्रश्नः अस्तु वा? भवान् कुतः आगच्छति अथवा भवती कुतः आगच्छति? उत्तरम् अहं किमपि तत्र भारते किमपि नगरं कोऽपि ग्रामः तद् नाम वदामः तः इति योजयामः अस्तु वा? यथा रामः पुनः अस्माकम् उदाहरणपदानि सन्ति किल रामः सीता जानकी वाहनम् इति अस्ति। रामः इति पदं भवति तत्र विसर्गः मास्तु रामतः इति वदामः। रामः रामतः इति वदामः। रामः तः न रामतः इति वदामः। सीता सीतातः इति वदामः। जानकी जानकीतः इति वदामः। तत्र तु भेदः नास्ति केवलं तः इति तत्र योजयामः। केवलं पुल्लिङ्गे विसर्गः न भवति। तथैव नपुंसकलिङ्गे वाहनम् इति अस्ति वाहनतः इति वदामः। वाहनं तः न वाहनतः इति वदामः अस्तु वा? उदाहरणं मन्दिरम् अर्चकः आगच्छति। अर्चकः नवनीत अर्चकः कुतः आगच्छति? अर्चकः मन्दिरतः आगच्छति। आगच्छति। इदानीं मन्दिरं नास्ति देवालयः पुल्लिङ्गे रामः। नवनीत अर्चकः कुतः आगच्छति? अर्चकः देवालयतः आगच्छति। आगच्छति अस्तु वा? नवनीत भवान् पृच्छतु विद्याश्रीधरन् उत्तरं वदतु। रावणः यदा वयं न जानीमः किं वक्तव्यं तदा तु भवान् कुतः आगच्छति भवती कुतः आगच्छति पर्याप्तम्। अस्तु अस्तु भवती कुतः आगच्छति? हा तत्र अपरमपि अस्ति केवलं किमपि नगरं ग्रामः तथा वक्तव्यम् इति नास्ति। एतदपि वक्तुं शक्नुवन्ति उद्यानम् अहम् उद्यानतः आगच्छामि। कार्यालयः अहं कार्यालयतः आगच्छामि। आपणः अहम् आपणतः आगच्छामि। चलच्चित्रमन्दिरं मूवी थियेटर् अहं चलच्चित्रमन्दिरतः आगच्छामि। किमपि वदामः अस्तु वा? नवनीत विद्याश्रीधरन् भवती कुतः आगच्छति? अहं गृहतः आगच्छामि। विद्याश्रीधरन् स्वतन्त्र भवती कुतः आगच्छति? अहं हैदराबाद नगरे आगच्छति। भाग्यनगरतः आगच्छामि। भाग्यनगरतः आगच्छामि। सम्यक्। स्वतन्त्र कृष्णाय कृष्णाय कुतः अस्ति? भवान् कुतः आगच्छति? कुतः आगच्छति? अहं चेन्नैनगरतः गच्छामि। आगच्छामि। आगच्छामि। कृष्णाय विद्याशिवकुमार भवती कुतः आगच्छति? अहं देवालयतः आगच्छामि। विद्याशिवकुमार चित्रा जयरामन् भवती कुतः आगच्छति? अहं मम भ्राता गृहतः आगच्छति। तत्र किं भवति? भ्रातुः गृहतः भ्रातुः। सो तदर्थमेव तत्र भ्राता इति भवति। भ्रातृ ऋकारान्तः पुल्लिङ्गः भ्रातृशब्दः। तस्य शब्दस्य रूपाणि न जानीमः। तदर्थमेव किं वदामः तत्र सहोदरः सहोदरस्य गृहतः सुलभं भवति। अहं मम सहोदरस्य गृहतः आगच्छामि। अहम् आगच्छामि। अस्तु नवनीत भवान् एवं तत्र स्थानानि लिखतु। मन्दिरं देवालयः कार्यः किञ्चित् नोट्स् मध्ये लिखतु। अनन्तरं भवान् तदा नवनीतः एकैकं हिण्ट् वर्ड् रूपेण वदति।
तदनुगुणं वयं तः योजयित्वा वाक्यं वदामः। इदानीं तु नवनीतस्य कृते किञ्चित् समयः आवश्यकः, सः लिखतु। सो तत्पूर्वं चित्रा भगिनी, गौरी भगिनी, चित्रा भगिनी पृच्छते, गौरी भगिनी भवती कुतः आगच्छति? गौरी भगिनी भवती कुत्र आगच्छति? कुतः आगच्छति? ओ कुतः, सारी, कुतः आगच्छति? भवती कुतः अहं देवालयतः आगच्छामि। गौरी भगिनी, सुन्दर महोदय। नवनीता हिंट वर्ड वदतु भवान्। भवनं। भवनं। गौरी भगिनी, सुन्दर। भवान् कुतः आगच्छति? अहं भवनतः आगच्छामि। सुन्दर, अनुराधा भगिनी। भवती कुतः आगच्छति? अनुराधा भगिनी वक्तुं शक्नोति वा? सा उक्तवती यत् पूर्वं सा न शक्यते इति। अस्तु, क्षम्यताम्। तर्हि सुन्दर, अनन्तरं विद्याश्रीधरन्। भवती कुतः आगच्छति? अहम् उद्यानतः आगच्छामि। उद्यानतः आगच्छामि। विद्याश्रीधरन्, स्वतन्त्र। भगिनी कुतः आगच्छति? स्वतन्त्र भगिनी। नवनीत महोदय, गृहम्। अहं गृहतः आगच्छति। गृहतः, गृहतः न। गृहतः आगच्छति। आगच्छामि, अहम् आगच्छामि। अहं गृहतः आगच्छामि। स्वतन्त्र कृष्णा अय्यर। कृष्ण महोदय, कुतः आगच्छति? अहम् आपणतः आगच्छामि। सम्यक्, उत्तमम्। तत्र कुत्र इति प्रश्नः, कुतः इति प्रश्नः। कुत्र तत्रापि स्थाननिर्देशः भवति, कुतः तत्रापि स्थानमेव अस्ति, परन्तु कुत्र इत्युक्ते किं, कुतः इत्युक्ते किं? तत्र एषः एव भेदः। कुत्र इत्युक्ते प्राप्तिस्थानम्। यत्र कोऽपि जनः अस्ति अथवा कोऽपि जनः गच्छति, प्राप्तिस्थानम्। कुतः इत्युक्ते मूलस्थानं प्राप्तिस्थानम्। उदाहरणं, कश्चित् जनः, प्रायः भवन्तः कर्णाटके बेङ्गळूरुनगरं जानन्ति, मैसूरुनगरं जानन्ति। सो बेङ्गळूरुनगरं, मैसूरुनगरं। कश्चित् जनः माधवः इति, माधवः बेङ्गळूरुतः मैसूरुनगरं गच्छति इति वाक्यं। माधवः बेङ्गळूरुतः मैसूरुनगरं गच्छति। माधवः कुत्र गच्छति? माधवः मैसूरुनगरं गच्छति। माधवः कुतः मैसूरुनगरं गच्छति? माधवः बेङ्गळूरुतः मैसूरुनगरं गच्छति। तत्र बेङ्गळूरुनगरमिति मूलस्थानं। कुतः? तत्र मैसूरुनगरं प्राप्तिस्थानं, तत्र प्राप्नोति सः। तत्र कुत्र इति प्रश्नः, अवगतं? सो कुत्र इत्युक्ते प्राप्तिस्थानम् इत्युक्ते सः अथवा तत्र अस्ति इति, तत्र तत्र कुत्र इति प्रश्नः। कुतः इति भवामः, कुतः इति वदामः, तत्र तु सः पूर्वं तत्र आसीत्, इदानीं तत्र नास्ति, ततः अन्यत्र गच्छति इति अर्थः, अवगतं? कुतः, कुत्र इति। इदानीं किं कुर्मः वयं? माधवः, तमेव स्वीकुर्मः। माधवः भारते, इदानीं तु वयं रामायणविषये इदानीं किञ्चित् ज्ञातवन्तः, अयोध्या राममन्दिरम् इति कृत्वा रामायणविषये किञ्चित् ज्ञातवन्तः। श्रीरामः भिन्नानि स्थानानि गतवान्, सः रामायणे तत्र अस्ति।
सः कुतः कुत्र गतवान् इति अस्ति। वयं रामस्य तत्र किं वदामः ऐटिनरी रामायणे पश्यामः, अस्तु वा? विद्या शिवकुमार भगिनी, भवती आरम्भं करोतु। रामः इति अस्ति, अयोध्या इति अस्ति, ततः शृङ्गवेरपुरम् इति अस्ति। शृङ्गवेरपुरम् इति तत्र गुहस्य स्थानं, तत्र गच्छति सः। वदतु। रामः अयोध्यस्य शृङ्गवेणीपुरं शृङ्गवेरपुरं शृङ्गवेरपुरं गच्छति। अयोध्यातः अयोध्यातः रामः अयोध्यातः शृङ्गवेणीपुरं गच्छति। शृङ्गवेरपुरम्। अस्तु। चित्रा भगिनी, शृङ्गवेरपुरतः भरद्वाजस्य आश्रमं गच्छति। भरद्वाजस्य आश्रमं। रामः शृङ्गवेरपुरतः शृङ्गवेरपुरतः रकारः रकारः वेर। रामः शृङ्गवेरपुरतः शृङ्गवेरपुरतः भरद्वाजस्य आश्रमं गच्छति। उत्तमं। गौरी भगिनी, ततः चित्रकूटं गच्छति। वदतु। भरद्वाजाश्रमतः चित्रकूटं गच्छति। सुन्दर महोदय, दण्डकम् अथवा दण्डकारण्यं। रामः चित्रकूटतः रामः चित्रकूटकतः दण्डकारण्यं गच्छति। विद्याश्रीधरं भगिनी, ततः पञ्चवटीं गच्छति। रामः दण्डकारण्यतः पञ्चवटीं गच्छति। अस्तु। स्वतन्त्रा भगिनी, पञ्चवटीतः कुत्र गच्छति सः? अहं पञ्चवटीतः रामेश्वरं गच्छामि। प्रथमं तु शबरी आश्रमः, ततः किष्किन्धा गच्छति। रामः गच्छति किल? सोरी, रामः पञ्चवटीतः शबरी आश्रमं गच्छति। शबरी स्थानं गच्छति। कृष्णायर् महोदय, ततः किष्किन्धां गच्छति सः। वदतु। एक्चुअली पंपा क्षेत्रं गच्छति प्रथमम्, अनन्तरं ततः किष्किन्धां गच्छति। रामः शबरी स्थानतः शबरी आश्रमतः पञ्चतीन् पंपा क्षेत्रं गच्छति। पंपा इति नदी। पंपा क्षेत्रं गच्छति। विद्या शिवकुमार भगिनी, पंपा क्षेत्रम् अस्ति, तत्र अस्ति इदानीं। ततः कुत्र गच्छति? किष्किन्धां गच्छति। रामः पंपा क्षेत्रतः किष्किन्धा गच्छति।
किष्किन्धां गच्छति। किष्किन्धां गच्छति। ध इति महाप्राणः तत्र किष्किन्धां गच्छति। चित्रा भगिनी किष्किन्धा रामेश्वर। रामः किष्किन्धातः रामेश्वरं गच्छति। गौरी भगिनी रामेश्वरतः लङ्का लङ्कानगरीं। रामः रामेश्वरतः लङ्कानगरीं गच्छति। सुन्दर महोदय ततः अयोध्या पुनः। Back. रामः लङ्कानगरतः अयोध्यां गच्छति। सम्यक्। एवं कुतः इति प्रश्नः। भवन्तः अपि एतस्य अभ्यासं कुर्वन्तु, अस्तु वा? पुनः किं, कुत्र, कति, कदा, कुतः इति एवं पञ्च ककाराः अभवन्। इदानीं षष्ठः ककारः, तत्र कथम् इति प्रश्नः। कथम् इति प्रश्नः। पुनः यदा नवनीत महोदय सूचयति स्म, केवलं किम् अनन्तरं कति तत्र त्रिषु लिङ्गेषु भवन्ति। अन्यत्र सर्वत्र तत्र कुत्र इति भवतु, कदा इति भवतु, कुतः इति भवतु, कथम् इति भवतु, अनन्तरं सप्तमः ककारः किमर्थम् इति भवतु, अन्य ककाराः अव्ययानि। तत्र अव्ययानि इत्युक्ते तत्र लिङ्गभेदः नास्ति। तत्र तेषु लिङ्गेषु अपि समानं रूपं भवति, वचनमपि किमपि नास्ति। तत्र वचनमेव न भवति, तेषु वचनेषु अपि समानं रूपम्। अस्तु वा? इदानीं कथम् इति प्रश्नः। कथम् इति प्रश्नः भवति, तत्र सामान्यतया तत्रापि द्विधा वयम् उत्तरं वदामः। एकम् उत्तरं भवति, उदाहरणं कापि क्रिया भवति, कोऽपि जनः किमपि करोति, सः तत् कार्यं कथं करोति इति वदामः। उदाहरणं नवनीतः सम्यक् वदति। नवनीतः कथं वदति? नवनीतः सम्यक् वदति। अथवा चित्रा भगिनी योगासनं करोति। चित्रा भगिनी कथं योगासनं करोति? चित्रा भगिनी सम्यक् योगासनं करोति। करोति, सम्यक् करोति। सुन्दरः खादति, शीघ्रं खादति इति वदामः। उदाहरणरूपेण सुन्दरः खादति। सुन्दरः कथं खादति? सुन्दरः शीघ्रं खादति। विद्या श्रीधरन् भगिनी, विद्या भगिनी मन्दं खादति। विद्या भगिनी कथं खादति? मन्दं खादति। कृष्णमहोदयः वाहनं चालयति। कृष्णमहोदयः कथं चालयति? कृष्णमहोदय मन्दं चालयति। गौरी भगिनी कथं चालयति? गौरी भगिनी शीघ्रं चालयति, शीघ्रं धावति, मन्दं चलति। तथा कथमिति प्रश्नः। सा क्रिया कथं भवति तथा वयं वदामः। तत्र एकविधम् उत्तरं। द्वितीयं विधं भवति, वयं किमपि कुर्मः, तन्निमित्तं किमपि साधनं भवति। उदाहरणम् अहं वदामि, अहं दूरवाणी अस्ति, अहं दूरवाण्या वदामि। अस्माकं संस्कृतवर्गः अस्ति, ज़ूम् इति किञ्चन साधनं, ज़ूम् माध्यमम् अस्ति। ज़ूम् माध्यमेन अस्माकं संस्कृतवर्गः भवति। संस्कृतवर्गः कथं भवति? संस्कृतवर्गः ज़ूम् माध्यमेन भवति। तत्र ज़ूम् माध्यमम् इति किञ्चित् साधनं भवति। रामः गतवान्, रामः सुन्दर महोदय, रामः लङ्कानगरतः अयोध्यां गतवान्। रामः लङ्कानगरतः अयोध्यां कथं गतवान्? रामः पुष्पकेण, पुष्पकविमानं, सः पुष्पकविमानेन गतवान् इति।
सो कृष्णमहोदय भवान् भारतं गच्छति, भवान् भारतं कथं गच्छति? विमानेन। कृष्णमहोदय भवान् भारतं कथं गच्छति? म्यूट् मध्ये अस्ति भवान् कृष्णमहोदय, अन्म्यूट्। अहं विमानेन भारतं गच्छामि। सम्यक्। विद्या शिवकुमार भगिनी, भवती आपणं गच्छति, वाहनं, भवती कथम् आपणं गच्छति? अहं वाहनेन आपणं गच्छामि। सम्यक्। चित्रा भगिनी, भवती द्विचक्रिका, द्विचक्रिका बैसिकल्, रेग्युलर् बैसिकल्, द्विचक्रिकया इति वदामः। सो भवती कार्यालयं गच्छति, भवती कथं कार्यालयं गच्छति? अहं कार्यालयं द्विचक्रिकायां गच्छति। द्विचक्रिकया इति। ओ द्विचक्रिकया गच्छामि। इदानीं भवन्तः लिखन्तु। आम्। रामः रामेण, लिखन्तु। रामः रामेण, सीता सीतया, जानकी जानक्या, जानक्याः न, जानक्या इति भवति। वाहनं वाहनेन, मीन् एतत् उदाहरणपदानि। इत्युक्ते रामः रामेण, चषकः चषकेन, चमसः चमसेन, दीपः दीपेन दीपः दीपेन, तथा अवगतं। तथैव सीता इति उदाहरणं, तत्र उदाहरणपदं सीता सीतया इति भवति। छुरिका, छुरिका भवति। महिला शाकाः, पलाण्डुः, वृन्ताकं, टोमेटो, किमपि आलुकम् इत्यादिकं सा कर्तयति। कथं कर्तयति? छुरिकया कर्तयति। छुरिकया कर्तयति। Instrument. नैफ् छुरिकया कर्तयति। अस्तु वा? छुरिका छुरिकया। तत्र सीता सीतया तथा छुरिका छुरिकया इति भवति। अस्तु वा? उदाहरणं तत्र वयं अन्नम् अथवा रोटिकां नयामः। एकं स्थानम् इतः तत्र नयामः। कथं नयामः? स्थालिकया नयामः। स्थालिका अस्ति, स्थालिकायाम् अन्नं स्थापयामः, नयामः। स्थालिका अस्ति, रोटिकां स्थापयामः, नयामः। कथं नयामः? स्थालिकया नयामः। स्थालिकया नयामः। तथैव जानकी इति उदाहरणपदं जानक्या इति भवति। लेखनी, लिखामः। कथं लिखामः? लेखन्या लिखामः। लेखन्या लिखामः। अंकन्या लिखामः। रामः, तत्र गंगा अस्ति, सः गंगया शृंगवेर पुरतः भरद्वाजाश्रमं गतवान्। सः शृंगवेरपुरम् एकस्मिन् तटे भवति, भरद्वाजाश्रमम् अन्यस्मिन् तटे भवति। सः गंगा मध्ये अस्ति, गंगया गतवान्। अथवा नावः भवति, नावेन गतवान्, अथवा नौकया गतवान्। नौकया गतवान्। तथैव वाहनम् इति उदाहरणपदं वाहनेन इति भवति। वाहनं वाहनेन। तत्र वयं पूजां कुर्मः,
पुष्पं वयं कथं पूजां कुर्मः? पुष्पेण पुष्पेण पूजां कुर्मः। पुष्पेण पूजां कुर्मः। अस्तु वा? हा, विमानं गच्छामः वयं कथं गच्छामः? विमानेन विमानेन गच्छामः। विमानेन गच्छामः। एवं साधनं यदा भवति तत्रापि कथमिति प्रश्नः। अस्तु वा? इदानीं एतस्य अभ्यासः भवतु। एकः एकं प्रश्नं पृच्छति, अन्यः उत्तरं वदति। कथमिति प्रश्नः। तत्र सामान्यं भवतु। उदाहरणं संस्कृतवर्गः अस्ति। संस्कृतवर्गः कथमस्ति? संस्कृतवर्गः सम्यक् अस्ति। संस्कृतवर्गः कथमस्ति? संस्कृतवर्गः समीचीनम् अस्ति। किमपि वक्तुं शक्नुमः। अस्तु वा? अस्तु। तत्र संस्कृतवर्गः समीचीनः अस्ति इति वक्तव्यं। तत्र कश्चित् भेदः वर्तते। तत्र न गच्छामः इदानीम्, अनन्तरं पठामः। अस्तु, कथमिति प्रश्नः। अस्तु वा? उदाहरणं, नवनीत, भवान् कार्यालयं गच्छति। भवान् कथं कार्यालयं गच्छति? अहं वाहनेन कार्यालयं गच्छामि। तथैव लोकयानं। लोकयानं नाम बस् इति भवति किल? लोकयानं, रेल्यानं, लोकयानेन, रेल्यानेन, तथा। अस्तु वा? सो नवनीत, गौरी भगिनी, कथमिति प्रश्नः। महोदय, भवती कथं कार्यालयं गच्छति इति अपि प्रष्टुं शक्यते वा? किमपि पृच्छतु। भवती कथं कार्यालयं गच्छति? अहं द्विचक्रिकया कार्यालयं गच्छामि। सम्यक्। गौरी भगिनी, सुन्दर महोदय। भवान् कथं कार्यालयं गच्छति? कार्यालयं मास्तु, भवान् मन्दिरं गच्छति। मन्दिरं गच्छति। किमपि। अहं लोकयानेन मन्दिरं गच्छामि। अस्तु, इदानीं गच्छति अस्ति, मास्तु, अन्यत् किमपि। उदाहरणं, पिबति, चषकः कथं पिबति? चषकेन पिबामि। खादति, हस्तः कथं खादति? हस्तेन खादति। चमसः कथं खादति? चमसेन। तत्र माता अस्ति, माता अथवा भगिनी परिवेशयति। परिवेशनं नाम भोजनमस्ति, कोऽपि खादति। माता अथवा भगिनी परिवेशयति, अन्नं ददाति, रोटिकां ददाति, परिवेशयति। परिवेशनम् इति वदामः। दर्वी, दर्वी, तत्र एवं भवति किल? दर्वी सारं स्थापयति अथवा एवं अन्नं योजयति तत्र। दर्वी इति वदामः। माता परिवेशयति। दर्वी, जानकी, जानक्या। माता परिवेशयति। माता कथं परिवेशयति? माता दर्व्या दर्व्या दर्वी, दर्व्या, दर्व्या दर्वी, दर्व्या परिवेशयति। अस्तु वा? सुन्दर महोदय, विद्याश्रीधरन्, कथमिति प्रश्नः। भवती कथं फलं खादति? फलं कथं खादति? अहं छुरिकया फलं पृच्छति। पुनः पृच्छति। भवती फलं कथं खादति? कथं खादति? अहं हस्तेन फलं खादामि। सम्यक्। विद्याश्रीधरन्, स्वतन्त्र। भगिनी, कथं परिवेशयति? परिवेशयति इत्युक्ते परिवेषणम्, अन्नं
परिवेशयति, रोटिकां परिवेशयति, Oh, अथवा क्वथितं, yeah. क्वथितं नाम साम्बार्, क्वथितं हम परिवेशयति। समसेन अस्तु, भोजनं चमसेन परिवेशयामि। परिवेशयामि। स्वतन्त्रा भगिन्याः गृहे लिमिटेड क्वांटिटीज चमसेन परिवेशयति। डायट डायट डयेट् आन् डयेट्। अस्तु, स्वतन्त्रा चषकेन भगिनी दर्वी, दर्व्या, दर्वी, दर्व्या, सर्विंग स्पून इति वदामः किल, दर्वी इति दर्वी। वदामः। ओके। दर्वी। स्वतन्त्रा भगिनी कृष्णा अय्यर महोदय। कृष्ण महोदय, कथं पिबति? कथं पिबति? अहं चषकेन पिबामि। कृष्णा अय्यर अनुराधा भगिनी। भवती कथं संस्कृतं पठति? अहम् अपि एतत् प्रश्नः एव I was going to ask. परन्तु उत्तरं वदतु इदानीम्। उत्तरं नास्ति महोदय। सम्यक् पठामि। सम्यक् पठामि इति इच्छामि, परन्तु पठामि किञ्चित्। पठामि। अस्तु, सम्यक्। अनुराधा भगिनी, विद्याशिवकुमार, कथमिति प्रश्नः? भवती कथं पूजां करोति? अहं पुष्पेन पूजां करोमि। तदपि भवति, अन्यदपि भवति। तत्र सावधानं नाम अवधानसहितम् इति अर्थः। इत्युक्ते कान्सन्ट्रेशन् तत्र भवति इति। अहं सावधानं पूजां करोमि। तत्र सावधानमिति किञ्चित् भिन्नं। तत्र किं भवति, तत्र अव्ययं भवति, तत्र न प्रविशामः। सावधानं तत्र भवति। यथा चषकेण, विमानेन, तथा अत्र न भवति। सावधानम् इत्येव वदामः। अथवा एकाग्रचित्ततया इति वदामः। सीतया एकाग्रचित्ततया इत्युक्ते तत्र अस्माकं मनः अस्ति, तथा अन्यत्र मनः अन्यत्र न गच्छति, अत्रैव भवति इति। एकाग्रचित्ततया अथवा एकाग्र मनसा किमपि वदामः। अस्तु, कथं पूजां करोति? पुष्पेण करोमि। अस्तु, सम्यक्। विद्या शिवकुमार, चित्रा भगिनी। भगिनी कथं लिखति? अहं लेखिन्या लिखामि। Oh yeah. लेखिन्या लिखामि। लेखिन्या लिखामि। अस्तु, उत्तमम्। एवं तत्र पुनः किं, कुत्र, कति, कदा, कुतः, कथम्, अन्तिमः ककारः भवति किमर्थम् इति। तत्र किमर्थम् इति तत्र तु कारणं किं तद् वदामः। तत्र किमर्थम्, उदाहरणं, वयं संस्कृतं पठामः। वयं संस्कृतं किमर्थं पठामः? संस्कृतम् आनन्दार्थं पठामः, ज्ञानार्थं पठामः, सन्तोषार्थं पठामः, कालयापनार्थं पठामः। किमर्थं पठामः इति, किमर्थम् इति। तत्र पुनः यदा प्रश्नः भवति, कथं वयं प्रश्नं पृच्छामः? कथमिति भवतु, किमर्थमिति भवतु, अथवा अन्य कोऽपि प्रकारः भवतु, तत्र उपायः कः? उपायः इत्युक्ते अस्माकं 12 पेज् हैण्डौट् अस्ति किल, वयम् उक्तवन्तः पेज् 5 and 6 तत्र क्रियापदानि सन्ति। तत्र प्रथमस्तम्भे क्रियापदानि सन्ति। गच्छति, पठति, क्रीडति, भवति, अस्ति इति क्रियापदानि सन्ति किल। ततः एकं क्रियापदं स्वीकुर्मः।
किमपि क्रियापदम् अस्तु वा उदाहरणं पठति अनन्तरं तत्र किमपि नामपदं योजयामः नामपदम् इत्युक्ते रामः सीता किमपि सीता पठति रामः पठति नवनीतः पठति अथवा भवान् पठति भवती पठति इति अस्तु वा प्रथमम् एकं क्रियापदम् अनन्तरम् एकं नामपदं मध्ये एवम् एकं ककारं योजयामः प्रश्नार्थकं पदं किमर्थं कथं किमपि उदाहरणं किमर्थम् इति प्रश्नः नवनीतः उदाहरणं पठति इति क्रियापदं भवान् इति तत्र योजयामि नवनीत भवान् किमर्थं पठति अहम् आनन्दार्थं पठामि हा सः तु नवनीतः आनन्दार्थं पठति सः तस्य तु ज्ञानमस्ति तदर्थमेव आनन्दार्थं पठति सः तावदेव एकं क्रियापदम् एकं नामपदं मध्ये ककारं योजयामि तावदेव अस्तु वा सुलभं नवनीत गौरी किमर्थमिति महोदय प्रश्नः हा भवती किमर्थं कार्यालयं गच्छति किमर्थं कार्यालयं गच्छति अहं तत्र किमर्थम् अस्ति किल तत्रापि यथा कुतः what इति अस्ति reason? एकक्षणं कुतः इति अस्ति तत्र कु तत्र स्थानं योजयामः उदाहरणं मैसूरुतः बेङ्गळूरुतः शृङ्गेरीतः अयोध्यातः तथा कु तत्र तः अत्र किमर्थम् अत्र किम् अर्थम् इति अस्ति किल किं तत्र किमपि कारणं योजयामः ज्ञानार्थम् आनन्दार्थं सन्तोषार्थं पीडनम् उदाहरणं मम पत्नी मम कृते कार्यं ददाति किमर्थं पीडनार्थं मम पीडनार्थं कार्यं वदति एतत् करोतु तत् करोतु इति तथा तत्र किम् अर्थमिति अस्ति किल किं तत्र किमपि योजयामः तावदेव यथा योग्यं नवनीत गौरी पुनः भवती किमर्थं कार्यालयं गच्छति अहं what do I say for earning money? धनम् अर्जयितुं धनार्जन इत्युक्ते अर्जयितुम् इति अर्थः धनार्जनार्थम् अथवा धनार्थमपि पर्याप्तम् अहं धनार्थं कार्यालयं गच्छामि अथवा कार्यार्थं कार्यमस्ति कार्यार्थं कार्यालयं गच्छामि गौरी सुन्दर किमर्थं भवान् किमर्थं मन्दिरं गच्छति अहं शान्त्यार्थं मन्दिरं गच्छामि शान्त्यर्थं शान्ति इति शान्त्यर्थं मनश्शान्त्यर्थं मन्दिरं गच्छामि सुन्दर अनुराध भवती किमर्थं विश्वविद्यालयं गच्छति भवती किमर्थं विश्वविद्यालयं गच्छति विश्वविद्यालयं ज्ञानसम्पाद्यार्थं अहं गच्छामि ज्ञानसम्पादनार्थं विश्वविद्यालयम् अथवा विद्यालयं गच्छामि अनुराधा अनन्तरं चित्र भवती किमर्थं हसति अहम् आनन्दार्थं हसामि सम्यक् चित्र विद्याश्रीधरन् भवती किमर्थं लिखति
अहम् उत्तीर्णार्थं परीक्षा पत्रं लिखामि। अस्तु सा तु स्पेसिफिकली उक्तवती परीक्षां लिखामि उत्तीर्णतां प्राप्तुं परीक्षां लिखामि। अस्तु सम्यक् प्राप्तं। विद्याश्रीधरन् स्वतन्त्र भवती किमर्थं योगासनं करोति? अहं आरोग्यार्थं योगासनं करोमि। स्वतन्त्र कृष्णायर् भवान् किमर्थं पिबति? पिपासा अस्ति तदर्थं सम्यक् पिपासा अस्ति इदानीं कृष्णायर् महोदय वदतु वदतु। पिपासा अस्ति अहं जलं पिबति। अहं जलं पिबामि। सम्यक् पिपासा अस्ति अहं जलं पिबामि। सम्यक् सम्यक्। तत्र अन्यः उपायः अस्ति। यदा वयं न जानीमः किं वक्तव्यम्, इदानीं यथा कृष्णायर् महोदय उक्तवान् पिपासा अस्ति तदर्थं जलं पिबामि। तदर्थं भवान् किमर्थं पिबति? पिपासा अस्ति एकं वाक्यं, तदर्थं पिबामि। तत्र वाक्यद्वयम् अभवत्। पूर्वम् उदाहरणम् अहं नवनीतं पृष्टवान्, भवान् किमर्थं पठति? नवनीतस्य उत्तरमासीत् अहम् आनन्दार्थं पठामि। एकमेव वाक्यं, तत्र आनन्दार्थं। किमर्थमिति प्रश्नः, आनन्दार्थमिति योजयामः। इदानीं पिपासा इति अस्ति, परन्तु वयं न जानीमः कथं वदामः। तदर्थमेव तत्र वाक्यद्वयं भवतु। मम पिपासा अस्ति तदर्थं, किमर्थम् इति अस्ति किल, उत्तरं तदर्थम् अहं पिबामि। अवगतवन्तः किल? वाक्यद्वयं, चिन्ता नास्ति, तदपि सम्यक् एव। कृष्णायर् विद्या शिवकुमार किमर्थं शिशुः रोदिति? शिशुः किमर्थं रोदिति? शिशुः अन्नम् अस्ति तदर्थं रोदति। बुभुक्षा अस्ति, बुभुक्षा खादितुम् इच्छति अथवा खादितुम् इच्छति तदर्थं रोदति। विद्या शिवकुमार गौरी भवती देवालयं किमर्थं गच्छति? अहं देवालयं पूजनार्थं गच्छामि। पूजार्थं गच्छामि। पूजार्थं गच्छामि। उत्तमम्। इदानीं सप्तककाराः अपि। गोविन्द महोदय एकः प्रश्नः। भुजाक्षार्थं बुभुक्षार्थं can we say बुभुक्षार्थं? बुभुक्षार्थमिति न वदामः। किमर्थम् इत्युक्ते तत्र किं भवति, तत्र एकरीत्या आङ्ग्लभाषा वदामः किल, कास् एण्ड् एफेक्ट् रूपेण। बुभुक्षा अस्ति तदर्थं खादति सत्यं, परन्तु बुभुक्षा निवारणार्थं खादति, न तु बुभुक्षार्थं। Somebody is not going to eat it for hunger, he is going to eat it to alleviate hunger. Tatra. I mean mitigate hunger. So tatra kim vaktavayamasti बुभुक्षा निवारणार्थम इति वक्तव्यम्। You don't feel hungry once you eat. Once you eat, the hunger will go away. तदर्थमेव बुभुक्षा निवारणार्थम
पिपासा निवारणार्थं पिबति, बुभुक्षा निवारणार्थं खादति, तथा वक्तव्यम्। अस्तु वा? परन्तु रोदिति सम्यक् अस्ति, बुभुक्षार्थं रोदिति, बिकास् आफ् हंगर्, तत्र सम्यक् अस्ति। किमर्थं रोदिति? बुभुक्षार्थं रोदिति। तत्रापि तदपि एकरीत्या सम्यक् नास्ति। तत्र सः शिशुः खादितुम् इच्छति, तदर्थमेव सः शिशुः रोदिति। तदर्थमेव वयं किं वदामः, सुलभम् इत्युक्ते यदा बुभुक्षा, पिपासा अथवा एतादृशं किमपि अस्ति, कारणमस्ति, तत्र वाक्यद्वयं वदामः। बुभुक्षा अस्ति तदर्थं सः खादति, पिपासा अस्ति तदर्थं सः पिबति, तथा। मिल्क्, सो क्षीरम् अस्ति तदर्थं रोदति। नो क्षीरमस्ति न, तत्र कारणं न भवति। क्षीरं पातुमिच्छति सः, he wants to drink milk, तदर्थं रोदिति तत्र। अथवा क्षीरम् आवश्यकं तदर्थं रोदिति, तथा वक्तव्यम्। अस्तु, इदानीं सप्तककाराणाम् अभ्यासं कृतवन्तः। अस्मिन् सप्ताहे तदेव भवतु, प्रतिदिनं भवन्तः। नवनीत लिखति वा? प्रथमः गृहपाठः सप्तककाराणाम् अभ्यासः प्रतिदिनम्। अस्तु वा? सप्तककाराणामपि कथं भवतु? उदाहरणं, सः कः? सः रामः। सः कुत्र वसति? सः अयोध्यायां वसति। सः कति इति प्रश्नः, परन्तु कथं वक्तव्यम्? अयोध्यायां कति जनाः सन्ति? अयोध्यायां लक्षशः जनाः सन्ति, लैक्स, तथा। अथवा रामस्य कति बालाः सन्ति? रामस्य बालद्वयम् अस्ति, तथा। अस्तु वा? सो कति इति प्रश्नः भवति, किञ्चित् विचिन्त्य प्रश्नः भवति। अस्तु वा? उदाहरणं, सः कः? सः रामः। सः रामः कुत्र वसति? सः रामः अयोध्यायां वसति। रामस्य कति बालाः? रामस्य बालद्वयम् अस्ति। रामः कदा शृङ्गवेरपुरं गच्छति? रामः रात्रिसमये शृङ्गवेरपुरं गच्छति। सः अयोध्यावासिनः अपि तस्य पृष्ठतः आगतवन्तः, तान् त्यक्त्वा सः गच्छति रात्रिसमये। यदा सर्वे निद्रां कुर्वन्ति तदा सः ततः गच्छति, रात्रिसमये गच्छति। कदा? रामः कुतः पञ्चवटीं गच्छति? रामः दण्डकारण्यतः पञ्चवटीं गच्छति। कुतः? रामः कथं अयोध्यां प्राप्नोति? रामः पुष्पकविमानेन अयोध्यां प्राप्नोति। रामः किमर्थं लङ्कां गतवान्? रामः सीतां पुनः प्राप्तुं, रावणं हन्तुं च, रावणस्य वधां कर्तुं च, एतदपि भवति, वयं न पठितवन्तः। तत्र अस्माकं क्रियापदकोष्ठकम् अस्ति किल? क्रियापदकोष्ठके प्रथमं किमस्ति? पठति। अनन्तरं किमस्ति? द्वितीयकालं क्रीडति। सेकेंड रो नास्ति, सेकेंड कालं पठतु। पठतु। तृतीयकालं किमस्ति? पठितवान् पठितवती। चतुर्थं पठिष्यति। पंचमं पठित्वा। षष्ठं पठितुं। पठितुम् इति अस्ति किल? तदपि किमर्थम् इति प्रश्नः, तस्य उत्तरं भवति। उदाहरणं, रामः लङ्कां किमर्थं गतवान्? रामः लङ्कां रावणं मारयितुं
गतवान् रावणं मारयितुम् अथवा रावणनिग्रहार्थं निग्रह आरम्भे तु सः रावणं मारयितुं न इष्टवान् परन्तु तस्य निग्रहः भवतु इति तदर्थं गतवान् अन्ततो गत्वा यदा सन्धिः न अभवत् यदा रावणः उक्तवान् ऐ अहं किमपि न करोमि भवान् किमपि करोतु इति उक्तवान् तदा एव युद्धस्य आरम्भः अभवत् अन्ततो गत्वा रावणस्य हननम् अभवत् रामः किमर्थं गतवान् रामः रावणस्य निग्रहार्थं गतवान् रावणं निग्रहणं कर्तुं अपि वयं वदामः किमर्थमिति प्रश्नः अस्तु वा अस्तु सप्तककाराणाम् अभ्यासं कुर्वन्तु तत्र प्रतिदिनम् एवं एकः प्रश्नः प्रश्नस्य उत्तरं तथा अभ्यासं कुर्वन्तु प्रतिदिनं कुर्वन्तु प्रतिदिनं सप्तककाराणाम् अभ्यासः सप्तदिनानि सप्तककाराः आहत्य न्यूनातिन्यूनं 49 प्रश्नाः 49 उत्तराणि 49 questions and 49 answers तथा अस्तु वा कुर्वन्तु सः प्रथमविषयः द्वितीयविषयः भवति तत्र क्रियापदकोष्टकमस्ति किल क्रियापदकोष्टकं स्वीकृत्य तत्र कालं 1 नवनीतः लिखतु प्रथमकालं कालं 1 कालं 3 पठितवान् पठितवती कालं 4 पठिष्यति इत्युक्ते कालः तत्र रामः गच्छति वर्तमानकालः रामः पठितवान् सीता पठितवती भूतकाले वाक्यं रामः पठिष्यति भविष्यत्काले वाक्यम् एवं तत्र 4 वाक्यानि अस्तु वा 4 वाक्यानि किमर्थं तत्र भूतकाले पठितवान् पठितवती इति लिङ्गभेदः अस्ति तदर्थमेव तत्र वाक्यद्वयं भवति तत् पठति पठिष्यति वर्तमानकाले भविष्यत्काले लिङ्गभेदः नास्ति क्रियापदं तत्र तु एकमेव वाक्यं भवतु पुल्लिङ्गे भवतु चिन्ता नास्ति अस्तु वा वाक्यचतुष्टयं तथा पेज् 5 and 6 आहत्य तत्र 40 क्रियापदानि सन्ति कति सन्ति 40 20 on page 5 20 on page 6 40 so 40 times 4 Sundar Mahodaya what is 40 times 4 160 160 वाक्यानि वयं रचयामः यथा रामः पठति रामः पठितवान् सीता पठितवती रामः पठिष्यति अस्तु वा रो 1 अभवत् रामः क्रीडति रामः क्रीडितवान् सीता क्रीडितवती रामः क्रीडिष्यति another 4 अभवत् मा लिखन्तु so you basically तत्र handout भवति किल भवतां handout 12 page handout अत्र अस्ति handout स्वीकुर्वन्तु तत्रैव अस्ति केवलं रामः सीता पर्याप्तम् अधुना तु रामायणकालः सर्वत्र so रामः सीता रामः पठति रामः पठितवान् सीता पठितवती रामः पठिष्यति तथा अवगतम् so प्रथमं भवति सप्तककाराणाम् अभ्यासः 49 तत्र प्रतिदिनं कुर्वन्तु प्रतिदिनं 7 ककाराणमपि द्वितीयं भवति आसप्ताहं within that whole week page 5 and page 6 column 1 column 3 skip column 2 don't worry about column 2 column 3 and column 4 4 वाक्यानि तत्र तथा 160 वाक्यानि तत्र कुर्वन्तु अस्तु वा एतद् गृहपाठद्वयं कुर्वन्तु पुनः अग्रिमसप्ताहे वयं मिलामः मङ्गलशुकम् उक्त्वा अस्तु वा महोदय प्रश्नः अत्र column 1 column 3 and 4 तानि एव column 3 and 4 तावदेव तर्हि 3 वाक्यानि प्रति क्रियापदस्य 4 किमर्थं भूतकाले पठितवान् पठितवती इति भवति तदर्थमेव तत्र वाक्यद्वयम् अस्तु अस्तु मीन् पुल्लिङ्गे वाक्यत्रयं स्त्रीलिङ्गे एकमेव वाक्यं भूतकाले अवगतम् अस्तु तर्हि नवनीतः भवान् मङ्गलशुकं वदति वा सर्वे भवन्तु सुखिनः आम्
सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ ॐ शान्ति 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 शान्तिः सम्यक् अत्र एतद् स्थगयामः।